अष्टमः सर्गः पुष्पकानुवर्णनम्। स तस्य मध्ये भवनस्य संस्थितम् महद्विमानम् बहुरत्नचित्रितम् प्रतप्तजाम्बूनदजालकृत्रिमम् ददर्श वीरः पवनात्मजः कपिः। तदप्रमेया प्रतिकारकृत्रिमम् कृतम् स्वयम् साध्विति विश्वकर्मणा दिवम् गतम् वायुपथे प्रतिष्ठितम् व्यराजतादित्यपथस्य लक्ष्मवत्। न तत्र किञ्चिन्न कृतप्रयत्नतो न तत्र किञ्चिन्न महार्करत्नवत्। न ते विशेषा नियता सुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत्। तपःसमाधान पराक्रमार्जितम् मनःसमाधान विचारचारिणम् अनेकसंस्थान विशेषनिर्मितम् ततस्ततस्तुल्यविशेषदर्शनम्। मनःसमाधाय तु शीघ्रगामिनम् दुरावरम् मारुततुल्यगामिनम् महात्मनाम् पुण्यकृताम् महर्धिनाम् यशस्विनाम् अग्र्यमुदामिवालयम्। विशेषमालम्ब्य विशेषसंस्थितम् विचित्रकूटम् बहुकूटमण्डितम् मनोभिरामम् शरदिन्दुनिर्मलम् विचित्रकूटम् शिखरम् गिरेर्यथा। वहन्ति यम् कुण्डलशोभितानना महाशना व्योमचरा निशाचराः निवृत्य विध्वस्तविशाललोचना महाजवाभूतगणाः सहस्रशः। वसन्तपुष्पोत्करचारुदर्शनम् वसन्तमासादपि कान्तदर्शनम् सपुष्पकम् तत्र विमानमुत्तमम् ददर्श तद्वानरवीरसत्तमः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायाम् संहितायाम् सुन्दरकाण्डे पुष्पकानुवर्णनम् नाम अष्टमः सर्गः।